ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्वरम्। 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 ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनेश्वरम्। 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 ॐ ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्वरम्। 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 ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनेश्वरम्। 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 ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्वरम्। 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 ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनेश्वरम्। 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 ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्वरम्। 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 ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामातन्सम्भुतं तन्नमामि शनेश्वरम्। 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 ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामातन्सम्भुतं तन्नमामि शनेश्वरम्।